मङ्गलश्लोकेन आरभामहे। कुत्र आरम्भणीयम्? सीता भवः पातु। श्लोकं स्वीकुर्वन्तु। सीता भवः पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च यो रावणार्य प्रतिमश्च देव्या विभीषणात्मा भरतोऽनुसर्गम्। सीता भवः पातु सुमन्त्रतुष्टः। एकं नाटैरागं मध्ये वक्तुं शक्यते। सुग्रीवरामः सह शत्रुघ्नलक्ष्मणगृहीत तत्र आरम्भणीयम् इति मन्ये। एकं क्षणं स्क्रीन् शेर् अपि कृत्वा करोमि चेत् सौकर्यं। शेर् पादमूलयोः पतितमिति सुष्ठु तर्कितं च जातं। समं बाष्पेन पतता तस्योपरि माप्यतः। ततः अप्रतिगृह्यमाणेषु अनुनयेषु आसन्न जरादोषैः स्वैः प्राणैः अस्मि शापितः। रामः शापितः अस्मि, स्वैः प्राणैः अस्मि शापितः। अप्रतिगृह्यमाणेषु अनुनयेषु, अनुनयः नाम प्रेम। तत् प्रेम अप्रतिगृह्यमाणं वर्तते। प्रतिग्रहः नाम स्वीकारः। दशरथेन यत् प्रेम दीयते तद् रामः न स्वीकरोति। कुतः? प्रेम सर्वदा दातव्यं। रामेण यत् प्रेम दीयते तद् दशरथः न स्वीकरोति, सः स्वकीयं प्रेम रामाय ददाति। इति अप्रतिगृह्यमाणेषु अनुनयेषु, अनुनयः न प्रतिगृह्यते स्म द्वाभ्यामपि परस्परं। सः नमस्करोति, अयं आलिङ्गति, एवं रीत्या अनुनयेषु। आसन्न जरादोषैः स्वैः प्राणैः अस्मि शापितः इति अस्ति। स्वैः प्राणैः शापितः उपालब्धः अस्मि इति अस्ति। महाराजेन यदि जरसा अभ्युपेतस्य पितुः मम प्राणान् रक्षिषसि तर्हि राज्यं गृहाण। एवमस्ति। जरसा अभ्युपेतस्य तत्र किमस्ति? स्वैः प्राणैः, जरादोषैः स्वैः प्राणैः अस्मि शापितः इति अस्ति। अर्थात् दशरथः वदति अहं जरायुक्तः भवामि। जरा नाम किं ज्ञायते किल? ओल्ड एज, मूप्। तेन अहं पीडितः अस्मि। यदि राज्यभारं त्वं न स्वीकरोषि चेत् जरादोषवशात् शीघ्रमेव अहं गमिष्यामि, अतः राज्यभारः भवता स्वीकर्तव्यः इति। जरादोषैः स्वैः प्राणैः, स्वैः नाम दशरथस्य स्वकीयं यत् स्वकीयाः ये प्राणाः, तैः अहं शापितः जातः। किं राज्यभारस्वीकरणरूपेण तस्य संरक्षणं कर्तव्यम् इति रीत्या। क्लिष्टः एव अन्वयः, व्याख्यानबलादेव इदम् अवगम्यते। पश्यतु, यदि जरसा अभ्युपेतस्य पितुः मम प्राणान् रिरक्षिषसि, रक्षितुम् इच्छसि, तर्हि राज्यं गृहाण। मम प्राणरक्षणं त्वया कर्तव्यं चेत् मम राज्यं त्वया स्वीकर्तव्यं। न चेत् पूर्वमेव जरया पीडितः अहं। बहु शीघ्रं इदं स्ट्रेस्फुल् जाब् खलु राज्यमिति। अतः तेन शीघ्रमेव अहं मरणं प्राप्स्यामि इति स्वकीयप्राणं किम् उच्यते, लिवरेज् रूपेण स्थापयित्वा राज्यभारं स्वीकारितवान् इति अस्ति। इति आगृहीतोऽहं महाराजेन इति भावः इति व्याख्यानवशादेव इदम् अवगम्यते। केवलपङ्क्तिपठनेन इदं नावगम्यते। पश्यतु, ततस्ततः सीता पृच्छति, अनन्तरं किं? तत्र स्वकीय इति पदमपि स्वकीयः तद्वत् स्वकीय न तन्नुडय, सर्वापि प्रथमा विभक्ति द्वितीया तृतीया सर्वमस्ति। स्वकीयः। स्वकीयैः स्वैः समानमेव, समान एव अर्थः। स्वैः प्राणैः, प्राणशब्दः एतादृशसन्दर्भे बहुवचने एव उपयुज्यते। उयिर् इति अर्थे प्राणशब्दः यदा भवति बहुवचने उपयुज्यते। ततस्ततः रामः, ततः ततस्तदानीं, तदानीम् इति भवेत्। तदानाम् इति अस्ति वा? तदानीं मम पुस्तके दोषः। शत्रुघ्नलक्ष्मणगृहीतघटे अभिषेके छत्रे स्वयं नृपतिना रुदता गृहीते सम्भ्रान्तया किमपि मन्थरया च करणे राज्ञश्शनैरभिहितं च न चास्मि राजा। शत्रुघ्नलक्ष्मणगृहीतघटे अभिषेके, अत्र एवम् अवगम्यते, भास
दृष्ट्या पट्टाभिषेकः पत्नीसहितस्य कृते न क्रियते, केवलं क्रियते इतिवत् तथा नीतवान् अस्ति। कुतः पट्टाभिषेकः जातः वा इत्येव सीता पृच्छति किल, किन्तु वेषः स एव अस्ति, तर्हि पट्टाभिषेको न जातः इत्यादिकं पटः शब्दः आरब्धः स्थितः एवं रीत्या वदति किल। तेन ज्ञायते सपत्नीकस्य सिंहासने उपावेशनं नास्ति पट्टाभिषेकसन्दर्भे इतिवत् मम भाति। अस्तु, शत्रुघ्नलक्ष्मणगृहीतघटे अभिषेके, शत्रुघ्नलक्ष्मणाभ्याम् अभिषेकार्थं घटः गृहीतः, गृहीतघटे अभिषेके सति सप्तमी इति चिन्तयामः। तादृश अभिषेके शत्रुघ्नलक्ष्मणगृहीतघटे अभिषेके इत्युक्तौ यस्मै सः अभिषेकः इति बहुव्रीहौ विग्रहः कर्तव्यः। शत्रुघ्नश्च लक्ष्मणश्च शत्रुघ्नलक्ष्मणौ, शत्रुघ्नलक्ष्मणाभ्यां गृहीतः घटः यस्मिन् अभिषेके, सः अभिषेकः शत्रुघ्नलक्ष्मणगृहीतघटः। तत्र सप्तमी विभक्तिः, सति सप्तमी, अवगतं वा भवता? शत्रुघ्नलक्ष्मणगृहीतघटे अभिषेके एकं, छत्रे स्वयं नृपतिना रुदता गृहीते, रुदता नृपतिना स्वयं छत्रे गृहीते। रुदता इति किमर्थम्? आनन्द अश्रु इति अवगच्छामः। छत्रे स्वयं नृपतिना रुदता गृहीते। एकं क्षणं, व्याख्याने किमपि लिखितवान्? समीचीनं, तदपि रोदनम् इति उच्यते। सम्भ्रान्तया, सम्भ्रान्तया नाम ससम्भ्रमं, सम्भ्रान्ति नाम परपरप्पु इति तमिळ् भाषया उच्यते। किमपि मन्थरया च कर्णे अभिहितम् इति अन्वयः। सम्भ्रान्तया मन्थरया, मन्थरा इति काचन वर्तते, सा सम्भ्रान्तिपूर्वकं किमपि राज्ञः कर्णे उक्तवती, तद् कर्मणि प्रयोगे अस्ति। सम्भ्रान्तया मन्थरया कर्णे, राज्ञः कर्णे शनैः किमपि अभिहितं, किमपि, किमपि नाम किमपि उक्तम्, अभिहितं नाम उक्तम्, अवगतं वा? ஏதோ ஒன்னத காதுல போய் சொன்னா பரபரப்போட, शनैः अभिहितं, राज्ञः कर्णे अभिहितं च, अभिहितं च तदपि जातं। त्रयः विषयाः सञ्जाताः। शत्रुघ्नलक्ष्मणाभ्याम् अभिषेकार्थं घटः गृहीतः, तादृश अभिषेकसन्दर्भे राजा च छत्रं स्वयम् आनन्दाश्रुना सह गृह्णन् वर्तते। तस्मिन् समये मन्थरया अपि किमपि कर्णे उक्तं, न चास्मि राजा, इदानीम् अहं राजा नास्मि इति जातं। तर्हि किम् अवगन्तव्यं? मन्थरया यद् उक्तं राज्ञः कर्णे, तद्वशात् अहं राजा न सञ्जातः इति। अस्माभिः तावत् अभिषेकात् पूर्वदिने कैकेयी निवेदितवती इति वद् गृहीतम्। अत्र तु अभिषेकपर्यन्तम् आगत्य स्थगितम् इति कविः स्वकीयरीत्या वदति। शत्रुघ्नः अस्मिन् स्थाने नास्ति, सह वर्तते। अस्ति शत्रुघ्नलक्ष्मणगृहीतघटे, अथवा शत्रुं हन्ति इति शत्रुघ्नः यः लक्ष्मणः, शत्रून् हन्ति इति शत्रुघ्नः। शत्रुघ्नः यः लक्ष्मणः, शत्रुघ्नश्च लक्ष्मणश्च इति मास्तु। सम्यगेव भवता इदम् अवगतं, मया तु इदं न स्मृतं। शत्रुघ्नः तु भरतेन सह तत्र अस्ति किल, व्याख्याने तत्र शत्रुघ्नः लक्ष्मणकनिष्ठः इति अस्ति, व्याख्याने अस्ति किल। राज्ञः शनैरभिहितं च न चास्मि राजा। सीता, प्रियं मे सीता, मम इदं प्रियं, भवान् इदानीं महाराजो न जातः, महाराज एव महाराजः, आर्यपुत्रे एव आर्यपुत्रः। इदानीं महाराजः चेत् अपॉइंटमेंट स्वीकृत्य मया आगन्तव्यं, गन्तव्यम्। इदानीम् अहं भवन्तम् आह्वयामि इति मम क्लेशः नास्ति इतिवत् सा स्वकीयसौकर्यं वदति। महाराज एव महाराजः, आर्यपुत्रे एव आर्यपुत्रः रामः। मैथिली, किमर्थं विमुक्तालङ्कारासि, किमर्थम् अलङ्कार विमोकः भवता कृतः? इदानीं सा तावत् चेट्या वल्कलं प्राप्य तद् धरन्ती अस्ति, अथ च रामस्य अभिषेकः इति ज्ञात्वा स्वकीय आभरणानि सर्वाणि दानरूपेण यच्छति, दत्तवती किल। इदानीं वल्कलं धरन्ती, आभरणानि च विमुक्तवती अस्ति। अतः रामः पृच्छति, किमर्थं विमुक्ता अलङ्कारा असि? विमुक्ताः अलङ्काराः यस्याः सा, विमुक्तालङ्कारा असि किमर्थं? सीता, न खलु तावद्
तावद् आबध्नामि न खलु तावद् आबध्नामि न खलु तथा नास्ति विमुक्तालङ्कारः नास्मि इदानीं धरामि इति अन्यत् आभरणं स्वीकरोति इति चिन्तयामः रामभवने सीतायाः भवने एव सा वर्तते तथा नास्ति इति किमर्थं विमुक्तालङ्कारः इति पृच्छति शोभनरूपेण स्त्रीभिः स्थातव्यम् इति अस्ति सर्वाभरणभूषिताभिः एव भवितव्यमिति धर्मशास्त्रम् अत एव अहल्या अनसूया आभरणानि ददत् यद्यपि सीता राज्यात् निर्गमनकाले वल्कलमेव धृतवती तथापि अरण्ये तत्र सुवासिन्या सर्वदा किम् आभरणैः सह स्थातव्यम् इति अनसूया आभरणानि यच्छति अतः तद्धर्मशास्त्रमपि एवम् अस्ति अतः न खलु तावद् आबध्नामि न खलु तावत् नास्ति एव तावद् इति शब्दस्य एवं रीत्या अर्थः तत्र बहु न खलु तावद् आबध्नामि झटिति एव अहं धरामि इत्यर्थे वदति आबध्नामि नाम बन्धनम् इदानीमेव सर्वेषाम् आभरणानां बन्धनं करिष्यामि इति रामः न खलु मास्तु इति रामः इदानीं वदति प्रत्यग्र अवतारितैः भूषणैः भवितव्यम् प्रत्यग्रावतारितैः भूषणैः भवितव्यं तथा हि कर्णौ त्वरापहृत भूषण भुग्नपाशौ संस्रंसिताभरण गौरतलौ च हस्तौ एतानि चाभरण भारनतानि गात्रे स्थानानि नैव समताम् उपयान्ति तावत् प्रत्यग्र अवतारितैः भूषणैः भवितव्यं प्रत्यग्र इत्युक्तौ वेरी रीसेंट्ली इत्यर्थः पदात् अर्थः न अवगम्यते प्रति नाम अग्रं नाम पुरोभागः प्रत्यग्रं नाम प्रतिपुरोभागः इत्यर्थः तथा नास्ति प्रत्यग्र नाम इदानीमेव अचिरात् इदानीमेव भूषणं विसृज्य स्थितवती वा त्वं तथा भाति मम इति रामः देव्याः चिह्नानि वर्णयति कथं कर्णौ त्वरापहृत भूषण भुग्नपाशौ भुग्नपाशः नाम कः अपसारित अलङ्कार भुग्न वक्रतां गतः पाशः ग्रन्थि समानः भूषणधारण आधारभागः ययोः तादृशौ कर्णौ वर्तेते समीचीनं त्वरापहृत त्वरया अतिवेगेन अपहृत भूषण भुग्नपाशौ भुग्नपाशौ नाम कर्णे आभरणार्थं पाशः अपि भवति पाशः नाम रज्जुविशेषः एवं तदपि स्वर्णमयः भवेत् अपहृत भूषण भुग्नपाशौ कर्णौ भवतः त्वरया अपहृत भूषण भुग्नपाशौ कर्णौ एवं संस्रंसित आभरण गौरतलौ हस्ते बहूनि आभरणानि ध्रियन्ते टैट् भवन्ति तदानीं संस्रंसः नाम वयुवर्द् संस्रंसित तत्र आभरणानां विसर्जनेन आभरण गौरतलौ च हस्तौ तत्र चिरम् आभरणं धृत्वा इदानीं मम अङ्गुलीयकमेव उदाहरणरूपेण करोमि अत्र पश्यतु अत्र कार्ष्ण्यम् अस्ति किल सूर्यकिरणवशात् तत् कार्ष्ण्यम् अत्र नास्ति गौरवर्णः अत्र वर्तते किञ्चित् अधिकगौरवर्णः यत्र आभरणस्य अभ्यासः वर्तते तत्र आभरण विसर्जनेनापि विसर्जनोत्तरमपि गौरवर्णः अधिकः दृश्यते तदुच्यते संस्रंसित आभरण गौरतलौ संस्रंसित आभरणानां संस्रंशवशात् गौरतलौ हस्तौ वर्तेते हस्तस्य विशेषणं संस्रंसितानि आभरणानि तत्र विग्रहे श्रमः अस्ति संस्रंसिताभरण गौरतलौ संस्रंसितानि आभरणानि संस्रंसिताभरणानि तैः तृतीया क्रियतां संस्रंसिताभरणैः गौरं तलं यस्मिन् हस्ते सः हस्तः संस्रंसिताभरण गौरतलः हस्तः तद्विवचने पुनः हस्तद्वयं वर्तते हस्तौ संस्रंसिताभरण गौरतलौ च हस्तौ दृश्येते एतानि च आभरण नतानि एतानि चाभरण भारनतानि गात्रे स्थानानि नैव समताम् उपयान्ति तावत् एकम् अन्यद् वदति आभरण भारनतानि आभरणं भाररूपेण
त्वचि अथवा अस्माकं देहे आभरणं भाररूपेण वर्तते तद्वशात् किञ्चिदिव नत कुयि अवनतं भवति गात्रम् अवनतं भवति तद् अत्र न दृश्यते सामान्यतः अत्र ध्रियते चेत् तत्र अङ्गदं वा बहु किं उच्यते कठिनं कङ्कणं तत्र दृढं कङ्कणम् अस्ति किल टैट् कङ्कणं तादृशसन्दर्भे अस्माभिः वाच् मध्ये अवगन्तुं शक्यते अत्र न भवति तत्र स्मार्ट् वाच् धरामः किल तदानीं किञ्चिदिव तत्र नम्रता भवति तादृशमेव सम्यक् संस्रंसित आभरणभारनतानि नतानि गात्रे स्थानानि कीदृशानि सन्ति आभरणभारेण नतानि सन्ति नैव समताम् उपयान्ति समतामेव न इदानीमपि न प्राप्तवन्ति सन्ति अतः मया अवगम्यते प्रत्यग्रावतारितैः भूषणैः भवितव्यम् इति अवगतं वा इत्युक्तौ इमानि चिह्नानि दृष्ट्वा रामः अनुमानं करोति इदानीमेव अचिरादेव आभरणानि विमुक्तवती तथा चिरकालम् आभरणरहिता आभरणशून्या देवी न तिष्ठति इदानीमेव खलु आभरणं विमुक्तवती कदाचित् नूतन आभरणधारणार्थमपि भवेत् अतः अहं त्वरयामि इति न चिन्तयताम् आभरणानि न सन्ति इतिवत् सः आनयति रामः अवगतं वा स्थानानि नैव समताम् उपयान्ति इदानीमपि समता न प्राप्ता अतः प्रत्यग्रावतारितैर्भूषणैर्भवितव्यम् इति रामः वदति अवगतं वा कर्णौ त्वरापहृतभूषणभुग्नपाशौ संस्रंसिताभरण गौरतलौ च हस्तौ एतानि चाभरण भारनतानि गात्रे स्थानानि नैव समताम् उपयान्ति तावत् सीता पारयत्यार्यपुत्रः अलीकमपि सत्यमिव मन्त्रयितुम् आर्यपुत्रः पारयति अलीकं नाम मिथ्या असत्यं तदपि सत्यमिव अहं चिराद आभरणं विमुक्त्य आभरणविमोकं कृत्वा एताभ्यां चेटीभ्यां सह अथवा आभिः चेटीभिः सह भाषणं कुर्वती अस्मि तथापि भवान् अर्थात् किम् अवगम्यते आभरणं चिरात् विसृज्यैव अहं तिष्ठामि तदपि इदानीं कृतमिव भवान् वर्णयति अतः आर्यपुत्रः पारयति शक्नोति पारयति नाम शक्नोति यू கேன் இயலுவீர்கள் உங்களுக்கு அது முடியும் அந்த அர்த்தம் अलीकमपि सत्यमिव मन्त्रयितुम् आर्यपुत्रः पारयति रामः तेन हि अलङ्क्रियतां तर्हि अलङ्क्रियताम् अहम् आदर्शं धारयिष्ये अहमेव आदर्शं धृत्वा तत् चेटी धरति रामः स्वयमेव अहं धरामि भवती आभरणानि धरतु तथा कृत्वा निर्वर्ण्य नाम आदर्शं स्वीकरोति इव नटनीयं वस्तुतः रङ्गे रङ्गमञ्चे आदर्शादिकं तत्सर्वं रिस्की अस्ति नाटके न आनेतव्यम् अतः अहम् आदर्शं धारयामि इति उक्त्वा सः आभरणं स्वीकृत्य एवं प्रकटयति तत्र भरतनाट्य मुद्रादिकं स्वीकुर्वन्ति तादृशमुद्रां काञ्चन स्वीकृत्य एवं स्थातव्यं तिष्ठ तथा कृत्वा मध्ये झटिति वदति तिष्ठ किञ्चित् झटिति आभरणधारणं मास्तु इति वदति आदर्शे वल्कलानीव किमेते सूर्यरश्मयः हसितेन परिज्ञातं क्रीडेयं नियमस्पृहा आदर्शे वल्कलानीव दृश्यते नाम इदानीं सीतां सर्वात्मना न दृष्टवान् सीता तु वल्कलमपि धरन्ती अस्ति किन्तु सीतायाः विमुक्ताभरणगात्राणि दृष्ट्वा तत्र रामः वर्णने प्रविष्टः इत्युक्तौ विमुक्ताभरणगात्रसौन्दर्यं पश्यन् देव्याः तादृश अङ्गेषु मनः दत्वा वस्तुतः ध्रियमाणं वल्कलमपि न दृष्टवान् इति ज्ञायते अवगतं वा कुतः विमुक्ताभरणगात्रस्य सौन्दर्यं वर्णयन् आसीत् इदानीं वल्कलं तु आदर्शे एव पश्यति इदानीम् अहम् आदर्शं प्रदर्शयामि इति वदन् तिष्ठ किमेदम् आदर्शे वल्कलानि इव किमेते सूर्यरश्मि अथवा सूर्यकिरणमेव सूर्यकिरणमपि ब्रौन् तत्र किञ्चित् एवं भवति तत्र प्रदोषकाले वा
प्रभातकाले एवं भवति किल किञ्चित् किमेते सूर्यरश्मयः वा अथवा कदाचित् आदर्शवशात् उपरि प्रतिच्छाया भवति सूर्यकिरणस्य तत् ब्रौन् कलर् भवति आदर्शं खलु धरति अतः किमेते सूर्यरश्मयः हसितेन परिज्ञातं क्रीडेयं नियमस्पृहा इदं हसितेन परिज्ञातं इयं क्रीडा अथवा नियमस्पृहा नियमे स्पृहा जाता वा नियमः नाम मनस अन्तःकरण इन्द्रियाणां नियमनं कंट्रोल ऋषिवृत्तिः नियमनं यमनियम इति वदामः नियमे स्पृहा जाता वा अथवा इयं क्रीडा वा हसितेन इदं परिज्ञातं वा हसितं नाम किञ्चित् परिहासार्थं किम् इदं ऋषिकुमारीणाम् आभरणम् अथवा ऋषिकुमारीणां वस्त्र अलङ्करणं मम कथं भवति इति कदाचित् चिन्तयन्ति किल तत् स्त्रीस्वभाव्यात् एवं ऋषिकुमारीणां वस्त्रं कीदृशं मम भवति इति वा हसितेन परिज्ञातं क्रीडेयं नियमस्पृहा इति बहून् प्रश्नान् करोति आदर्शे वल्कलानीव किमेते सूर्यरश्मयः हसितेन परिज्ञातं क्रीडेयं नियमस्पृहा इति बहून् प्रश्नान् क्रमेण रामः करोति तदानीम् अवदातिके किमेतत् इति रामः एव अनुवर्तते वा अतः देवीयाः निकटे वल्कलं दृष्ट्वा अवदातिकायाः निकटे अवदातिके किमेतत् इति पृच्छति अवदाति भर्तः किन्नु खलु शोभते न शोभते इति कौतूहलेन आबद्धानि इयं क्रीडा एव इति वदति किन्नु खलु शोभते किन्नु खलु इति मिलित्वा किं नु खलु इति त्रीणि पदानि मिलित्वा एकः प्रयोगः कर्तव्यः तत्र पदच्छेदोऽपि न युक्तः किन्नु खलु एन्नता इति वदामः किल என்னதான் இது வந்து நல்லா இருக்கு என்னதான் வல்கலமா இருந்தாலும் நல்லா இருக்கா இல்லையா நமக்கு மேட்சா இருந்தா இல்லையா நமக்கு ஃபிட்டா இருந்தா அந்த வல்கலத்துல நம்ம நல்லா இருக்கோமா இன்னொருத்தரோட ட்ரெஸ்ஸிங் ஸ்டைல் வெளியூர்லாம் போனா அந்த ஊர் ஸ்திரீகளோட ட்ரெஸ் போட்டுப்போம்ல மார்வாடி அந்த மாதிரி போட்டுப்போம் அந்த மாதிரி பண்ணி பாக்குறோம் டர்பன் கட்டி பார்ப்போம் நமக்கே அந்த உண்டு அது கிண்ணு கலு என்னதான் அப்படின்னு ஒரு ஸ்ட்ரெஸ் பண்ற அர்த்தம் இது என்னதான் பாத்துருவோமே அந்த அர்த்தத்துல கிண்ணு கலு शोभते न शोभते इति कौतूहलेन आबद्धानि इति कौतूहलं क्यूरियासिटी तेन आबद्धानि रामः मैथिली किमिदम् इक्ष्वाकूनां वृद्धालङ्कारः त्वया धार्यते अस्ति अस्माकं प्रीतिः आनय मैथिली वदति किमिदम् इदं किमस्ति इक्ष्वाकूनां वृद्धा अलङ्कारः इक्ष्वाकवः वार्धके मुनिवृत्तयः ह्यः अपि अस्माभिः चिन्तितं किल रघुवंशे अस्ति तत्र वृद्धावस्थायां कालिदासेन उक्तं भागवतेऽपि एवमस्ति अस्माभिः चिन्तितं तत्र राजानः किं कुर्वन्ति सर्वं भारं कुटुम्बभारमपि राज्यभारमपि सर्वं त्यक्त्वा आश्रमं वनं गच्छन्ति वने एव तपः कुर्वन्ति एवमेव मरणं प्राप्नुवन्ति एवमस्ति पूर्वकाले एवमासीत् वृद्धालङ्कारः त्वया धार्यते अस्ति अस्माकं प्रीतिः वृद्धानाम् उपरि रामस्य बहु प्रीतिः सर्वदा भवति अतः ऋषिपत्नीनाम् उपरि या प्रीतिः सा प्रीतिः रामेण प्रकट्यते अस्ति अस्माकं प्रीतिः आनय तदा वल्कलम् आनय इति वदति मा खलु आर्यपुत्रः अमङ्गलं भणतु इति मम सीता तु स्वकीयधारणे तत् फैशन् वत् पश्यति मम सम्यक् भवति वा न वा इति चिन्तयति किन्तु रामेण धर्तव्यं चेत् अमङ्गलं मा वदतु इति वदति मा खलु आर्यपुत्रः अमङ्गलं भणतु इति रामः मैथिली किमर्थं वारयसि इति पृच्छति सीता उज्जिताभिषेकस्य आर्यपुत्रस्य अमङ्गलमिव मे प्रतिभाति उज्जिताभिषेकस्य आर्य इत्युक्तौ उज्जितं नाम त्यक्तम् इदानीमेव अभिषेकः भविष्यति इति आरभ्य अभिषेको न भविष्यति इति जातं झटिति वल्कलमपि धरति चेत् इदं किञ्चित् अमङ्गलं कुतः ये वल्कलं धृत्वा अरण्यं गच्छन्ति ते राज्यं त्यक्त्वा गच्छन्ति सामान्यतः राज्यं त्यक्तं भवान् भवने राजभवने मा तिष्ठतु इति किमपि नोक्तं किल इदानीं राज्यत्यागः झटिति वल्कलस्वीकरणम् इदं द्वयमपि मिलित्वा अहं पश्यामि अतः मम अमङ्गलं भाति इति सीता वदति अवगतं किल अयम् अभिप्रायः अवगतो वा तथा च राज्यत्यागः वृद्धैः क्रियते यैः राज्यत्यागः क्रियते तैः वनमपि गम्यते भवता तु राज्यत्यागः कृतः
उज्जिताभिषेकः भवान् हम्म, उज्जितः अभिषेकः येन हम्म, सः भवान् उज्जिताभिषेक त्यक्ताभिषेकः भवान् अस्ति तादृशस्य आर्यपुत्रस्य वल्कलधारणम् अमङ्गलं मम भाति कुतः अरण्यं तु न गन्तव्यं किल हम्म, इति प्रतिभाति रामः मा स्वयं मन्युम् उत्पाद्य परिहासे विशेषतः शरीरार्धेन मे पूर्वम् आबद्धा हि यदा त्वया मन्युम् उत्पाद्य परिहासे विशेषतः स्वयं परिहासे विशेषतः स्वयं मन्युमुत्पाद्य शरीरार्धेन मे पूर्वम् आबद्धा हि यदा त्वया अत्र कस्य विशेषणमिति अवगमने तात्पर्यं तु गृहीतं मया पश्यतु तत्र पत्नी इत्युक्तौ शरीरार्धम् इति तत्र भगवान् परमेश्वरः अपि भवान्यासः अर्धनारीश्वररूपेण एवमेव प्रकटयति किल किं पत्युः पत्न्याश्च समं स्थानं भवति इति तद्वत् शरीरार्धेन मे पूर्वं त्वया आबद्धा किम् आबद्धा हि यदा त्वया आबद्धा का आबद्धा इति आबद्धा इति शब्दस्य विशेषणं न अवगम्यते वल्कलम् इति चेत् आबद्धम् इति भवेत् एवं किल एकं क्षणं व्याख्यानं पश्यामि मा स्वयमिति मम परिहासे त्वदुपभुक्तवल्कलयाचनात्मके विशेषतः विशेषेण स्वयम् आत्मनैव मन्युं दुःखं मा एवमस्ति वा व्याख्याने वल्कला आबद्धाः शरीरशोभार्थम् उपयुक्ताः तत्र यदा त्वया मे मम रामस्य शरीरार्धेन देहार्धभागभूतेन जायालक्षणेन कुत्र अस्ति तदेव व्याख्यानं वा मम निकटे यदा त्वया मे मम रामस्य शरीरार्धेन न आरम्भात् पठामि विनोदवचसि मया भवत्या परिहितस्य वल्कलस्य याचने विधीयमाने ततः भाविनः अमङ्गलस्य आशङ्कया मा व्यथिष्टाः इत्यर्थः खेदभावे कारणम् उपन्यस्यति शरीरार्धेन यदा त्वया मे मम रामस्य शरीरार्धेन देहार्धभागभूतेन जायालक्षणेन जाया नाम पत्नी पत्नीरूपं यत् शरीरार्धं तेन अर्धाङ्गेन पूर्वं मद्याचना अवसरतः प्रागेव वल्कलाः आबद्धाः वल्कलः वल्कलौ वल्कलाः इति अस्ति वा इति बहुवचने अस्ति वल्कलं नास्ति वा तत्र वल्कलम् इति वल्कलः वल्कलो वल्कलाः इत्यपि पुल्लिङ्गशब्दः अपि अस्ति इति भाति आबद्धाः इति बहुवचने यतैः उक्तं किल अत्र वेद उद्धर अर्धो वा एष आत्मनो यत्पत्नी इति अस्ति इति श्रूयते इति हि श्रूयते इति त्वं च वल्कलं वसानासति ममापि वल्कलवसनत्वं विहितवती एव असि त्वं वल्कलं धरन्ति मम वल्कलं धारितवती एव कुतः मम शरीरार्धं त्वम् इति अस्तु मा इत्युक्तौ मा तथा न क्रियतां किं स्वयं मन्युः नाम अत्र दुःखम् इति अर्थं कृतवन्तः न अत्र दुःखम् इति व्याख्यानस्वारस्य ज्ञायते परिहासे विशेषतः परिहाससन्दर्भे विशेषतः मम कोपः मम दुःखं मा उत्पादय अहमपि परिहासार्थं खलु मम कथम् अस्ति इति पृच्छामि अतः स्वयं मन्युम् उत्पाद्य मम विषये स्वयं मन्युम् उत्पाद्य यदा त्वया आबद्धाः वल्कलाः शरीरार्धेन मे पूर्वं यदा त्वया आबद्धाः तदानीं मन्युं मा उत्पाद्य मन्यु दुःखं मम मा उत्पादनं कुरु दुःख उत्पादनं मम मा कुरु इति अर्थे मा कुरु इति किमपि स्वीकर्तव्यम् इति सः वदति नेपथ्ये हा हा महाराजः इति बैक्ग्रौण्ड् स्क्रीन् मध्ये हा हा महाराजः इति क्रन्दनं श्रूयते सीता आर्यपुत्र किमेतत् एवं श्रुत्वा रामः आकर्ण्य नारीणां पुरुषाणां च निर्मर्यादो यदा ध्वनिः सुव्यक्तं प्रभावामीति मूलेन दैवेन ताडितं तूर्णं ज्ञायतां शब्दः नारीणां पुरुषाणां च निर्मर्यादः मर्यादा नाम सीमा लेवल निर्मर्यादः नाम लेवल अतिरिच्य सीमातिरिक्त शब्दः ध्वनिः यदा भवति
सुव्यक्तं प्रभवामीति मूले दैवेन ताडितम् इति अस्ति। सुव्यक्तं प्रभवामि दैवेन भागधेयेन प्रभवामीति मूले प्रधानस्थाने महाराजरूपे ताडितं प्रहृतं न तु शाखायां स्कन्धे वा कृतः प्रहारः इति। किं नारीणां पुरुष निर्मर्यादो यदा ध्वनिः तस्य कोऽर्थः यदा स्त्रीणां वनितानां पुरुषाणां च सीमानम् अतिक्रान्तः ध्वनिः खेदप्रकाशकः समयः शब्दः सुव्यक्तं सुखेन अनुमेयं कारणम् अस्य कलकलस्य इति भावः। यस्मात् निर्मर्यादः ध्वनिः श्रूयते तस्मात् सुव्यक्तं प्रभवामि सुव्यक्तम् अहं प्रभवामि किं दैवं नाम भाग्यं तत् सुव्यक्तं प्रभवामि किमपि कर्तुम् अहं शक्नोमि इति दैवेन मूले ताडितं मूले नाम वृक्षस्य अधो भागे ताडितं यदा भवति तेनैव नार्यः वा पुरुषाः वा निर्मर्यादं ध्वनिं कुर्वन्ति इत्युक्तौ भाग्येन मूले ताडनं ये प्राप्तवन्तः ते एव एवं क्रन्दन्ति। तूर्णं ज्ञायतां शब्दः स्पष्टतया अयं शब्दः कः इति ज्ञायताम् इति। काञ्चकीयः प्रविश्य परित्रायतां कुमारः काञ्चकीयः अन्तः प्रविशति कुमारः परित्रायतां नाम संरक्ष्यतां रक्षणस्य विषयो भवतु कुमारस्य संरक्षणं भवतु इति प्रार्थयते। रामः आर्य कः परित्रातव्यः अत्र परित्रातव्य अपेक्षः कः अस्ति इत्युक्ते रक्षणस्य अपेक्षः कः महाराजः रामः महाराज इति आर्य ननु वक्तव्यम् एकशरीरसंक्षिप्ता पृथिवी रक्षितव्या इति। महाराजः परित्रातव्यः इत्युक्तौ एकशरीरसंक्षिप्ता पृथिवी रक्षितव्या इति भवता वक्तव्यं। कुतः महाराज एव पृथिवीं रक्षति इति कृत्वा एवं वक्तव्यम्। अथ कुतः उत्पन्नोऽयं दोषः कुतः कस्मात् कारणतः अयं दोषः उत्पन्नः इति पृच्छति। अवगतं वा? काञ्चकीयः यत्र अनवगमः अस्ति तत्र स्पष्टतया भवद्भिः अवगन्तव्यम्। अवगतं वा? नाम किञ्चित् एकैकस्मात् पदात् अयम् अर्थः कथं गृहीतः इति ज्ञातव्यम्। काञ्चकीयः स्वजनात् रामः स्वजनात् इति हन्त नास्ति प्रतीकारः नाम रेमेडी। स्वजनात् राज्ञः दोषः उत्पन्नश्चेत् अस्य रेमेडी एव नास्ति। स्वजनः एव राज्ञः एतादृशपरिस्थितिम् आनयति चेत् तस्य रेमेडी नास्ति एव खलु। तस्य பதில் பண்றதுக்கு ஒண்ணுமே இல்லையே அது பதிலுக்கு ஒண்ணும் பண்ண முடியாது। शरीरेरिः प्रहरति हृदये स्वजनस्तथा अरिहि नाम शत्रुः द्वेष्यः सः किं करोति शरीरे प्रहरति हृदये स्वजनः कदा कुत्र प्रहर्तुं शक्नोति हृदये प्रहरति। कस्य स्वजनशब्दो मे लज्जाम् उत्पादयिष्यति कस्य विषये इदानीं स्वजनशब्दः मम लज्जाम् उत्पादयिष्यति इत्युक्ते यः राज्ञं प्रहृतवान् सः स्वजनः इति भवान् वदति। इदानीं तं स्वजनशब्देन वक्तुं मम लज्जा भवति। कुतः यः राज्ञः दोषम् आनयति सः स्वजनः इति भवान् वदति किन्तु इदानीं स्वजन इति वक्तुं मम लज्जा आगच्छति इति वदति। अवगतं वा? नास्ति प्रति स्वजनादिति हन्त नास्ति प्रति शरीरे अरिः प्रहरति हृदये स्वजनस्तथा कस्य स्वजनशब्दो मे लज्जाम् उत्पादयिष्यति। इतः परं भवान् स्वजनशब्दस्य वाच्यत्वेन यं वक्ष्यति सः मम लज्जाम् उत्पादयिष्यति। अवगतं वा? तस्य विषये स्वजनशब्दः मम लज्जाम् उत्पादयिष्यति इति वदति। काञ्चकीयः तत्र भवत्याः कैकेय्याः इति वदति। किम् अम्बायाः तेन हि उदर्केण गुणेन अत्र भवितव्यम्। उदर्केण गुणेन इति अस्ति। उदर्क शब्दस्य कोऽर्थः पश्यतु। उदर्केण उत्तरफलेन गुणेन समीचीनम्। इत्युक्तौ देवी कैकेयी किमपि राज्ञः दोषम् आनयति चेत् भाविकाले तस्य किञ्चित् सौख्यं भविष्यति इत्यर्थः। उदर्केण गुणेन अत्र भवितव्यं नाम आरम्भे यदा युद्धकाले अपि कैकेयी दशरथस्य रथम् अन्यत्र नीतवती
सः पलायितवान् वा राज्ञः तथा न सः किञ्चित् श्रमं स्वीकृत्य पुनः युद्धं कृतवान् किल अतः भाविकालीन मङ्गलार्थमेव कैकेयी किञ्चित् करिष्यति एवं रीत्या किञ्चित् वयम् अवगच्छामः उदर्केण उदर्कशब्दस्य कः अर्थः उत्तरफलम् उदर्कः इति शब्देन उच्यते अन्यत्र कुत्रचित् एतादृशः प्रयोगः अस्ति वा इति पश्यामः उदर्केण गुणेन अत्र भवितव्यं काञ्चिकीयः कथमिव श्रूयतां यस्या शक्रसमो भर्ता पश्यतु मया पुत्रवती च या फले कस्मिन् स्पृहा तस्याः येन अकार्यं करिष्यति अकार्यं येनाकार्यं करिष्यति अकार्यं येन करिष्यति अनुस्वारः स्यात् यस्याः भर्ता शक्रसमः शक्रः इन्द्रः भर्ता इन्द्रसमः इन्द्रस्यापि उपकारं करोति सः एवं वयं जानीमः तत्र किं किं चम्पूरामायणेपि दशरथस्य तादृशश्लोकः अस्ति यत्कीर्तिस्तिलकायते मया उक्तमस्ति वा भवता उक्तमस्ति यत्कीर्तिस्तिलकायते सुरवधू सङ्गीतगोष्ठीमुखे इति अत्र इन्द्रस्यापि उपकारं करोति असुरवधार्थं तत् पूर्वकाले राजानः एवम् आसन् शरीरेण सह स्वर्गलोकं गत्वा बहवः आसन् शक्रसमो भर्ता मया पुत्रवती च या इत्युक्तौ अहं जन्म प्राप्तवान् इति कृत्वा सा पुत्रं मां पुत्ररूपेण चिन्तयति तथा च मया भरतेन इति न मया पुत्रवती च या कैकेयी फले कस्मिन् फले तर्हि स्पृहा भर्ता शक्रसमः अहं मया किमपि साधयितुं न शक्यते इति अस्ति वा तादृशः अहं पुत्रः यस्याः भवामि पुत्ररूपेण यस्याः निकटे आचरामि अस्याः तादृश महिलायाः अन्यस्मिन् कस्मिन् फले स्पृहा तस्याः भवेत् येन अकार्यं करिष्यति येन अकार्यं नाम अकर्तव्यकार्ये प्रवृत्तिं येन करिष्यति तस्याः असाध्यं किमपि नास्ति कुतः पिता शक्रसमः अहं पुत्ररूपेण तिष्ठामि तस्याः अपेक्षितं सर्वं लभ्यते इति स्थिते अन्यस्मिन् कस्मिन् फले स्पृहा भवेत् यद्वशात् अकार्यं करिष्यति अकार्यं नाम पापम् इत्यर्थः कार्यं नाम पुण्यं नाम कर्तव्यम् इत्यर्थे अकार्यं नाम अकर्तव्यम् इत्यर्थे पापम् इत्यर्थे अकार्यं येन अकार्यं करिष्यति इति नाम दोषः दशरथस्य विषये केन दोषः कृतः इति खलु प्रश्नः स्वजनेन स्वजनः कः कैकेयी तर्हि तस्याः का न्यूनता अकार्ये प्रवृत्तिं किमर्थं करिष्यति इति प्रश्नं करोति तदानीं काञ्चिकीयः कुमार अलम् उपहतासु स्त्रीबुद्धिषु स्वम् आर्जवम् निक्षेप्तुं तस्याः एव खलु वचनात् भवदभिषेकः निवृत्तः इति काञ्चिकीयः वदति कुमार अलम् उपहतासु स्त्रीबुद्धिषु उपहतम् इत्युक्तौ पाळापोण इत्यर्थः अडिक्कपट्ट ताक्कपट्ट स्त्रीबुद्धिषु स्त्री स्वाभाव्यं सर्वां विषयेण सर्वासां स्त्रीणाम् एवमिति नास्ति किन्तु सः यस्मिन् समये वञ्चितः वर्तते काञ्चिकीयः अपि इदानीं राज्यवशात् वञ्चितः अतः तेन तस्य मुखात् इदं डैलाग् आगच्छति उपहतासु स्त्रीबुद्धिषु स्वम् आर्जवम् उपनिक्षेप्तुं भवान् ऋजुस्वभावः अस्ति स्ट्रैट् फार्वर्ड् अस्ति भवतः आर्जवम् अर्थात् स्ट्रैट् फार्वर्ड्नेस् तत् उपहतासु स्त्रीबुद्धिषु निक्षेप्तुम् अलम् உபஹதாசு பாழா போன ஸ்திரீகளுடைய புத்தியில உங்களுடைய நேர்மையை நீங்க என்ன பண்றீங்க அங்க ஆரோபணம் பண்ணிட்டு இருக்கீங்க அது பண்ணாதீங்க நீங்க உங்களை மாதிரி இருக்க மாட்டா எல்லாரும் அப்படின்னு சொல்றோம்ல சர்வேபி பாதிருஷாக ந பவந்தி தத்ராபி உபஹதாசு ஸ்திரீ புத்திஷு ஸ்வம் ஆர்ஜவம் பாழா போன ஸ்திரீகளுடைய புத்தியில உங்களுடைய நேர்மையை ஆரோபம் பண்றது போரும் तस्याः खलु वचनात् तस्याः वचनादेव खलु भवता अभिषेकः निवृत्तः उंगलुடைய अभिषेकम पट्टाभिषेकम அவளுடைய वचनत्ताल अल्लवो निवृत्तियाच तेन वचनेन रामः आर्य गुणाः खलु अत्र मम पट्टाभिषेक निवृत्तिः इति गुणाः खलु इति काञ्चिके कथमिव श्रूयताम् इति श्लोकः आरभ्यते श्वः पठामः मङ्गलश्लोकः
सीता भवः पातु सुमन्त्रतुष्टः रामः सह लक्ष्मणश्च यो रावणार्यप्रतिमश्च देव्या विभीषणान् भरतोऽनुसर्गम्